षड्विरेचनशुभाश्लितीयमघायाभ्याखास्यामः इतिहासमाः भगवानात्रेयः इह खलु षड्विरेचनशतानि भवन्ति षड्विरेचनाशयाः पञ्चकषायोन्नयः पञ्चविधं कषायकल्पनं पञ्चाशन् महाकषायाः पञ्चकषायशतानि इति संग्रहः षड्विरेचनशतानि इति यदुक्तं तदिह संग्रहेणोदाहृत्य विस्तरेण कल्पोपनिषदि व्याख्यास्यामः त्रयस्त्रिंशद्योगशतं प्रणीतं फलेषु एकोनचत्वारिंशज्जीवोक्तेषु योगाः पञ्चचत्वारिंशदिक्ष्वाकुषु भावार्गवः षष्टिधा भवति योगयुक्तः कुटजस्त्वष्टादशधा योगमेति कृतवेधनं षष्टिधा भवति योगयुक्तं शामात्रिवृद्योगशतं प्रणीतं दशापरे चात्र भवन्ति योगाः चतुरङ्गुलो द्वादशधा योगमेति लोद्रं विधौ षोडश योगयुक्तं महावृक्षो भवति विंशति योगयुक्तः एकोनचत्वारिंशत् सप्तलाशङ्खिन्यो योगाः अष्टचत्वारिंशद्दन्ति द्रवन्त्यो इति षड्विरेचनशतानि षड्विरेचनाश्रया इति क्षीरमूलपत्रपुष्पफलानीति पञ्चकषाययोनय इति मधुकषायोम्ना कषाय कटुक्षाय स्निग्धकषाय कषाय कषाय कषायश्चेति तन्त्रे सञ्जानो पञ्चविधं कषाय कल्पनमिति तद्यथा स्वरसः कल्कः श्रुतः शितः भाण्टः कषाय इति यन्त्रनिष्पीडिता द्रव्याद्रसः स्वरस उच्यते यः पिण्डो रसपिष्टानां सकल्कः परिकीर्तिता वह्नौ तु क्वथितं द्रव्यं श्रुतमाहुश्चिकित्सकाः द्रव्यादापोत्थिता तोये प्रत्येनिशि संस्थिताः कषायो यो विनिर्याति स शीतः समुदाहृतः क्षिप्तोष्णतोये मृदितं तत्फाण्टं परिकीर्तितं तेषां यथा पूर्वं बलाधिक्यम् अतः कषाय कल्पना व्याध्यातुर्बलापेक्षिणी न त्वेवं खलु सर्वाणि सर्वत्रोपयोगिनी भवन्ति पक्षं च इति यदुक्तं तदनु व्याख्यास्यामः तद्यथा जीवनीयो गृहणीयो लेखनीयो भेदनीय सन्धानीयो दीपनीय इति षट्कः कषायवर्गः पल्योपर्ण्यः कण्ठ्यो हृद्य इति चतुष्कः कषायवर्गः तृप्तिघ्नो शोघ्नः कुष्ठघ्नः कण्डूघ्नः किन्निघ्नो विषघ्न इति षट्कः कषायवर्गः स्तन्यजननः स्तन्यशोधनः शुक्रजननः शुक्रशोधन इति चतुष्कः कषायवर्गः स्नेहोपकः स्वेदोपको वमनोपको विरेचनोपक आस्थापनोपको नुवासनोपकः शिरो विरेचनोपक इति सप्तकः कषायवर्गः कृष्णानिग्रहणो हितानिग्रहण इति त्रिकः कषायवर्गः पुरुषसंग्रहणीयः पुरुषविरजनीयो मूत्रसंग्रहणीयो मूत्रविरजनीयो मूत्रविरजनीय इति
कषायवर्गः कासहरः श्वासहरः शोथहरोज्वरहरः शमहर इति पञ्चकः कषायवर्गः दाहप्रशमन शीतप्रशमन उदरप्रशमनो अङ्गमर्दप्रशमन शूलप्रशमन इति पञ्चकः कषायवर्गः शोणितस्थापनो वेदनास्थापनः संज्ञास्थापनः प्रजास्थापनो वयस्थापनः इति पञ्चकः कषायवर्गः इति पञ्चाशन्महाकषायः महतां च कषायाणां लक्षणोदाहरणार्थं व्याख्याता भवन्ति तेषामेकैकस्मिन् महाकषाये दशदशावयविकान् कषायान् व्याख्यास्यामः तान्येव पञ्चकषायशतानि भवन्ति। जीव कर्षपका उमेदा महामेदा काकोली क्षीर काकोली मुद्रपर्णी माश पर्थ्यो जीवन्ति मधुक्मिति दशेमानि जीवनीयानि भवन्ति क्षीरिणी राजक्षवकाश्वगन्धा काकोली क्षीर काकोली वात्यायनी भद्रौदनी भारद्वाजी पयस्य स्नगन्धा इति दशेमानि ब्रह्मणीयानि भवन्ति मुस्तकुष्ठहरिद्रादारुहरिद्रावचाति विषाक्तुरोहिणी चित्रचिरबिल्वहैमवद्य भवन्ति सुहाकुर्भूकाग्निमुखी चित्रा चित्रचिरबिल्वशङ्खिनी शकुलादनी स्वर्णक्षीरिण्य इति भेदनीयानि भवन्ति मधुपधुपर्णि प्रश्निपर्ण्यम्बष्टकी समङ्गामोचरसधातकी लोत्रप्रियङ्गुफलानीति दशेमानि सन्धानीयानि भवन्ति विप्पली मूलचव्यचित्रकशृङ्गवेराम्लवेत्त समरिचा जमोदा भल्लात् कास्ति हिङ्गुनिर्यासा इति दशेमानि दीपनीयानि भवन्ति इति षट्कः कषायवर्गः ऐन्द्रवृषभ्यतिरसर्च प्रोक्ता पयस्याश्वगन्धा स्थिरारोहिणी बलातिबला इति दशेमानि बल्यानि भवन्ति पद्मकोशीरं धुक्मञ्जिष्ठा सायिवापयस्यासितालता इति दशेमानि वर्यानि भवन्ति सायिवेक्षुमूलमधुपिप्पलिद्राक्षाविदारी कैटर्यहंसपादि बृहति कण्टकारिका इति दशेमानि कण्ठ्यानि भवन्ति आम्राम्रातकली कुचकरमर्दवृक्षाम्लाम्लवेत्तसकुवलवदरदारिं मातुलुङ्गानि ति दशेमानि हृद्यानि भवन्ति इति चतुष्कः कषायवर्गः नागरचव्यचित्रकविडुम्बुडुवागुरु शिवजामुस्तपिप्पै पटोलानीति दशेमानि तृप्तियानि भवन्ति कुट्टजबिल्वचित्रकनागरादिविशाभयाधन्वयासकदारु हरिद्रावचाचव्यानीति दशेमान्यशोघ्नानि भवन्ति खविराभयावलखरिद्रांष्कर सप्तपर्णारक्वधकर वीरविडङ्ग जाति प्रवाला इति दशेमानि कुष्ठघ्नानि भवन्ति चन्दन्नलकृप्तमालनक्तमालनिम्बकुटजसर्षपमधुक् तारुहरिद्रामुस्तानीति
दशेमानि कन्दुघ्नानि भवन्ति। शिवमत्सकण्डीरके बुकविरङ्गनिर्गुङ्गी किणिश्वदंष्ट्रा वृषपर्णिका कुपर्णिका इति दशेमानि किमिघ्नानि भवन्ति। हरिद्रा मञ्जिष्ठा सुवहा सूक्ष्मैला पालिन्दी चन्दनकल्पशिरीशसिन्धुवारश्लश्मातका इति दशोमानि विषघ्नानि भवन्ति। इति षड्गः कषायवर्गः वीरणशालि षष्टिकेक्षुवालिका दर्भकुशकाशगुन्द्रे प्रकटकतृणमूलानीति दशेमानि स्तन्यजननानि भवन्ति। पाठामहौषधसुरदारुमुस्तमूर्वा कुरुचिवत्स अफल्किराततिक्तकट्टुरोहिणि सारिवा इति दशेमानि स्तन्यशोधमानि भवन्ति। जीवकर्षभक्काकुलि क्षीरकाकुलि मुत्कपर्णिमाशपर्णमेनिदावृद्धरुहा जटिलाकुलिङ्गा इति दशेमानि शुक्रजननानि भवन्ति। कुष्ठैलवालकफलसमुद्रफेन कदम्बनीर्यासेक्षुकाण्डेक्ष्विक्षुरकवसुकोशिराणीति दशेमानि शुक्रशोधनानि भवन्ति। इति चतुष्कः कषायवर्गः मधुपर्णी मेधा विदारिका कुली क्षीरकालुली जीवक जीवन्ति शालपर्ण्य इति दशेमानि स्नेहोपगानि भवन्ति। शोभाञ्जनकैरण्डार्कवृष्टिर पुनर्नवाय वतिलकुलतमाशबदराणीति दशेमानि स्वेदोपगानि भवन्ति। मधुमधुकोविदारकर्बुदारणि पवितुलबिम्बीषण पुष्पी सदा पुष्पा प्रत्यक्पुष्य इति दशेमानि वमनोपगानि भवन्ति। द्राक्षाकाश्मरेय परुषका भयामलकपीबीतकुमलबदरकरकन्दुपीलूनीति दशेमानि वीरजनोपगानि भवन्ति। बिल्वपिपली कुष्ठसर्षपवचावत्स अफलशतपुष्पा मधुमदनफलानीति दशेमान्यास्थापनोपगानि भवन्ति। भवन्ति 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 त्रिवृत्तिल्वपिप्पली कुष्ठसर्षपवचावत्स अफलशतपुष्पा मधुमदनफलानीति दशेमान्यास्थापनोपगानि भवन्ति। रास्नासुरदारुबिल्वमदनशतपुष्पा वृष्टिर पुनर्नवाश्वदंष्ट्राग्निमान्तशोनाका इति दशेमान्यनुवासनोपगानि भवन्ति। ज्योतिष्मतिक्षवकमरिचपिप्पली विडङ्गशीघ्रसर्षपापा मार्गतण्डुलश्वेता महाश्वेता इति दशेमानि शिरोविरचारोपगानि भवन्ति। इति सप्तकः कषायवर्गः जम्वाम्रपल्लवमातुलुङ्गाम्लबदरदाडिमयवयष्टिकोशीरं इति दशेमानि षडिनिग्रहणानि भवन्ति। नागरधन्वयवासकमुस्तपर्पटकचन्दन किराततिक्तकगुरुचिरिवेरधान्यकपटोलानीति दशेमानि तुषानि ग्रहणानि भवन्ति। शतिपुष्करमूलपदरबीजकण्टकारी काबृहति वृक्ष रुहाभयपिप्पली दुरालभाकुलीरशृङ्ग इति दशेमानि हिक्कानि ग्रहणानि भवन्ति। इति त्रिकः कषायवर्गः भवन्ति। भवन्ति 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 भवन्ति। ज्योतिष्मतिक्षवकमरिचपिप्पली विडङ्गशीघ्रसर्षपापा मार्गतण्डुलश्वेता महाश्वेता इति दशेमानि शिरोविरचारोपगानि भवन्ति। इति सप्तकः कषायवर्गः
जम्वाम्रपल्लवमातुलुङ्गाम्लबदरदाडिमयवयष्टिको क्षीरमृल्लाजा इति दशेमानि षडीनि ग्रहणानि भवन्ति नागरधन्वयवासकमुस्तपर्पटकचन्दन किराततिक्तकगुरुचीरिवेरधान्यकपटोलानीति दशेमानि तुषानि ग्रहणानि भवन्ति षटि पुष्करमूलबदरबीजकन्तकारी काबृहति वृक्ष लोहावया पिप्पली दुरालभाकुलीरशृङ्ग इति दशेमानि हिकानि ग्रहणानि भवन्ति इति त्रिकः कषायवर्गः भवन्ति ताम्रास्थितपङ्नोद्यमोऽजरस् अस्मं ददाति पुष्पपद्मपद्मकेशराणीति दशेमानि पुरीशसङ्गहणीयानि भवन्ति जम्बुशल्लकित्वकच्छुरामधुकशाल्मलिः ग्रीवेष्टकपृष्ठमृत्पयस्योत्पल्लतिलकाव्रा इति दशेमानि पुरीशवीरजनीयानि भवन्ति जम्वाम्रप्लक्षवट्टपतितनोडुम्बराश्वत् तपल्लतकाश्मन्तकसोमवल्का इति दशेमानि मूत्रसङ्ग्रहणीयानि भवन्ति पद्मोत्पलनलिनकुमुदसौगन्धिकपुण्डरी कशतपत्रं दुःखप्रियङ्गुधातकी पुष्पाणि दशेमानि मूत्रवीरजनीयानि भवन्ति वृक्षादनीश्वतं श्रावसुप्वशिरपाषाणभेदतर् कुशकाशकुन्द्रेत् दत्तमूलानि दशेमानि मूत्रवीरजनीयानि भवन्ति पञ्चकः कषायवर्गः द्राक्षाभयामलकपिप्पली दुरालभा शृङ्गी कण्टकारिका वृश्चिरपुनरवातामलक्य इति दशेमानि कासहराणि भवन्ति षटी पुष्करमूलाम्लवेतशैलाहिङ्ग गुरुसुरसातामलकी जीवन्ति चण्डा इति दशेमानि श्वासहराणि भवन्ति पाटलाग्निमन्थस्यो नागबिल्वकाश्वर्यकण्टकारिका बृहती शालपर्णी वृष्णिपर्णी गोशूरका इति दशेमानि श्वयतुहराणि भवन्ति सारिवा शर्करा पाठा मञ्जिष्ठा द्राक्षा पीलुपरुषकाभयामलकपिभीतकानीति दशेमानि ज्वरहराणि भवन्ति द्राक्षा खर्जूरप्रियालपतरदाडिम फल्गुपुरुषकेक्षूयवषष्टिका इति दशेमानि श्रमहराणि भवन्ति इति पञ्चकः कषायवर्गः
चंदन काश्मय फलमधुका शर्करानि लोत्पलो शीर्षारिवा गुरुचिरि बेराणि तितशेमनि दह प्रशमनानि भवन्ति तगरा गुरुधान्यक शृङ्गवेरभूति कवचा कण्टकार यभिमन्थशोनाकपिपल्य इति दशेमानि शीतप्रशमनानि भवन्ति प्रियाल्बदर खदिर कदर सप्तपर्णाश्वकर्णार्जुनासनानि मेदातिथि दशेमन्युदर्द प्रशमनानि भवन्ति विदारी गन्धा पृश्निपर्णी बृहति कण्टकारी कैरण्डकाकोली चन्दनो शिरैला मधुकानिति दशेमन्यङ्गमर्द प्रशमनानि भवन्ति पिप्पली मूलचव्य चित्रकशृङ्गवेरमरिचा जमोदा जगन्धा जाजी गण्डीराणीति दशेमानि शूलप्रशमनानि भवन्ति इति पञ्चकः कषायवर्गः मधुमधुकरुधिरमोचर समृद्धपाललोत्रगैरिकप्रियङ्गुशर्करालाजा इति दशेमानि शोणितस्थापनानि भवन्ति शालक फलक कदम्बमकद्दुम्बमोचर सशिरीशवञ्जुलैलवालुकाशोका इति दशेमानि वेदनास्थापनानि भवन्ति हिन्दुकैतर्याणि मेदावचाचोरकवयस्था गोलोमि जटिलपलकशाशोकरोहिण्य इति दशेमानि संज्ञास्थापनानि भवन्ति ऐन्द्रीपीब्राह्मवीशप्रवीर्या सहस्रवीर्या मोघा व्यथा शिवारिष्टावाक्यपुष्टि विश्वक्सेन कान्ता इति दशेमानि प्रजास्थापनानि भवन्ति अमृताभयाधात्ति मुक्ता श्वेता जीवन्त्यतिरसामण्डूकपर्णिस्थिरा पुनर्नवा इति दशेमानि वयस्थापनानि भवन्ति इति पञ्चकः कषायवर्गः इति पञ्चभैष्टान्यभिसमस्य पञ्चाशन् महाकषाय महतां च कषायानं लक्षणोदाहरणार्थं व्याख्याता भवन्ति न हि विस्तरस्य प्रमाणमस्ति न चाप्यति संक्षेपबुद्धिनां सामर्थ्याय उपकल्पते तस्मादनति संक्षेपेण नति विस्तरेण चोपतिष्ठा एतावन्तो ह्यलमल्पबुद्धिनां व्यवहाराय बुद्धिन्तां च स्वलक्षण्यानुमानयुक्तिकुशलानामनुक्तार्थज्ञानायेति एवं वादिना भगवन्तमात्रेयमग्निवेश उवाच नैतानि भगवन् पञ्चकषायष्टानि पूर्यन्ते तानि तानि हेवाङ्गान्युपप्लवन्ते तेषु तेषु महाकषायेषु इति तमुवाच भगवानात्रेयनैकदेवम् बुद्धिमन्ता द्रष्टव्यम् अग्निवेशम् एकोऽपि ह्यनेकां संज्ञानां लभते कार्यान्तराणि कुर्वन् तद्यथा पुरुषो बहुना कर्मणां करणे समर्थो भवति स यद्यत् कर्म करोति तस्य कर्मणः कर्तृकरणकार्यसम्प्रयुक्तं तत्तद्गौणं नाम विशेषं प्राप्नोति तद्वदौषधद्रव्यमपि द्रष्टव्यम् यदि चैत
समर्थं स्यात् कस्ततोऽन्यति चेदुपधारयितुमुपदेष्टुं वा शिष्येभ्य इति यतो यावन्ति यैर्द्रव्यैर्विवचनशतानि षट् उक्तानि सङ्ग्रहेण तथैवैषां षडाश्रयाः रसालवणवर्ज्याश्च कषाय इति सञ्चिताः तस्मात् पञ्चविधा योनिः कषायाणाम् उदाहृता तथा कल्पनमप्येषामुक्तं पञ्चविधः पुनः महत्ताञ्च कषायाणां पञ्चाशत् परिकीर्तिताः पञ्च चापि कषायाणां शतान्युक्तानि भागशः लक्षणार्थं प्रमाणं हि विस्तरस्य न विद्यते न चालमति संक्षेपः सामर्थ्यानुपकल्पते अल्पबुद्धेयं तस्मान्नाति संक्षेपविस्तरः मन्दानां व्यवहाराय बुधानां बुद्धिवृद्धये पञ्चाशत् गुह्यं वर्गः कषायाणाम् उदाहृतः तेषां गर्भसु बाह्येषु योगमाभ्यन्तरेषु च संयोगं च प्रयोगं च यो वेद स भीषफलः इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने षड्विरर्जनष्टाशतियो नाम चतुर्थोऽध्याय इति भेषजचतुष्कः